शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमस्तुते। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतं गमय। अथ पंचमोऽध्यायः कर्म संन्यासयोगः। अर्जुन उवाच संन्यासः कर्मणा कृष्ण पुनर्योगं च शंससि यच्छ्रेयहेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयस्करा उभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। नेहः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्बन्धो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथग्बालाः प्रवदन्ति न पण्डिताः एकम् अव्यवस्थितः सम्यक् उभयो विन्दते फलम्। यत्साङ्ख्ये प्राप्यते स्थानं तद्योगैरभिगम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखम् आत्मयोगतः। योगयुक्तो मुले ब्रह्मा न चिदेवाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः। सर्वभूतात्मा भूतात्मा कुर्वन्नपि च लिप्यते। गोपाल कृष्ण भगवान की जय। सद्गुरुनाथ महाराज की जय। Well done. Very good.